ஸ்ரீமன்னாராயணீயம் 84வது தசகம் குருக்ஷேத்திரம் செல்வது. क्वचिदत तपनोपरागकाले पुरिनिददत् कृतवर्मकामसूनो यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाक्यं बहुतरजनताहिताय तत्र त्वमपि पुनर्विनिमज्जय तीर्थक्तोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलता कुरु पाण्डवातिमित्रैः तव खलु दयिता जनैः समेता तृपतसा द्वयिकाडभक्तिभारा तदुदित भवता हृति प्रकारैः अतिमुमुते सममन्य भामिनीभिः तदनु च भगवन्निरीक्ष्य गोपान् अधिकुतूहलोपगम्यमानयित्वा चिरतरविरहातुराङ्गरुयिकाः बहु भवतु सरसं त्वमन्वयासि सपदि च भवदीक्षणोत्सवेन प्रमुमुषितामान हृदां निदम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृत्यतरे कुचेन्यलैषीः रिपुजनकलहैः पुनः पुनर्मे समुपगधैर्यति विलम्बनाभूत् इति कृतपरिरम्भने द्वयीद्राकादिविवशा खलु राधिका निलील्ये अभगतविरहव्यधास्तदा ताः रहसि विधाय तदा तत्त्वबोधम् परमसुखसिदात्मकोऽहमात्ममेति उदयतु वक्स्फुटमेव चेतसीति सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुत्तवोपदेशैः समभवदमुतः परन्तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवरनिवहैस्तवात पित्रा दुरितसमाय शुभानि भृज्यमाणैः द्वयि सदि किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तासौ सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहिताः त्रिमासमात्रं भवदनु शङ्कर सम्पुरेव बेजुः व्यभगं समये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीदगेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द.